मित्रों नमः संस्कृताय। मैं शिव मिश्र केंद्रीय संस्कृत विश्वविद्यालय लक्ष्मणपुर परिसर से शास्त्री शिव मिश्र यूट्यूब समूह में आप लोगों का हार्दिक स्वागत अभिनंदन करता हूं। मित्र, आज हम आप सभी लोगों के समक्ष कुछ प्रश्नों का श्रृंखला लेकर के उपस्थित हुआ हूं। आप लोग, आशा करता हूं कि आप लोगों को ये बहुत ही लाभप्रद होगा और हमारे लिए भी, साथ ही साथ हमारा भी अध्ययन होता रहता है। तो आप लोगों तक ये मैं संदेश पहुंचाना चाहता हूं इस वीडियो के माध्यम से। कुछ प्रश्नों की श्रृंखला आप लोगों के समक्ष प्रस्तुत कर रहा हूं। आप लोग देखें, लाभ उठावें, लोगों तक पहुंचावें, लाइक करें, सब्सक्राइब करें, शेयर करें। मित्र, द्विस्थानीयो देवः भवति सूर्यः, अर्थात सूर्य कौन से देव हैं? द्विस्थानी हैं। जैसा कि दशतई ऋग्वेद का अपर नाम है, आप लोग भी जानते हैं। दशतई शब्देन उच्यते ऋग्वेदः। रिक्तानुसारम मुख्यतः देवताः त्रिशः, 3 प्रकार के देवता बताते हैं। निरुक्त के अनुसार जब आप देवता का स्वरूप पढ़ेंगे तो उसमें आया है षड्भाव विकार देवता स्वरूप विचार ऋचाम त्रैविध्यम, अर्थात जो देवता स्वरूप जब है, जब देवताओं के स्वरूप के बारे में जब पढ़ेंगे आप, निरुक्त में भी आया है, तो वहाँ पर आप देख सकते हैं कि देवताओं के जो मुख्य भाग हैं 3 बताए हैं। मैत्रायणी संहिता वर्तते यजुर्वेदस्य, लक्षणात्मकः ब्राह्मण ग्रंथो भवति 10 भवति, विश्वामित्र नदी संवादो वर्तते ऋग्वेदस्य 3 मंडले वर्तते, आत्मनस्तु कामाय सर्वं प्रियं भवतु इति समुक्तं बृहदारण्यक उपनिषदि। उपनिषदा प्रतिपाद्यते ज्ञानकांडम, वेदस्य अपौरुषेयत्वं स्वीकरोति। मैक्स मूलर मतानुसारं मृग इत्युक्ते अत्र वर्तते ऋग्वेदस्य कालो वर्तते, अर्थात मैक्स मूलर के अनुसार ऋग्वेद का काल है 400 ईसा पूर्व। ऋग्वेद संहितायां अष्टक संख्या वर्तते, अष्टक संख्या अस्ति। ऋग्वेद संहिता में अष्टकों की संख्या है, तो यहाँ गलत है लिखा है, तो 8 है। ऋग्वेद संहिता में अष्टकों की संख्या 8 है, मंडलों की संख्या 10 है। वेदांगेषु छंदः उपमीयते पादाभ्याम, उपादान ग्रहणात् इत्यनेन पुष्यते सतकार्यवादः। जन्म मरण करणानाम इत्यनेन सिद्धं पुरुषबहुत्वं, कर्तृत्वं धर्मः अस्ति मूल प्रकृतेः, चैतन्यम अस्ति पुरुषस्य, जीवन मुक्तिः अस्ति वेदांत दर्शने, व्यानः वायुर्वर्तते सर्वशरीरगः, वेदांत सारस्य कर्ता वर्तते सदानंदः, अनुबंधः अस्ति 4, प्रत्यक्ष ज्ञानम अस्ति इंद्रियार्थ सन्निकर्ष ज्ञानम प्रत्यक्ष ज्ञानम, तंतुपटयोः अस्ति संबद्धः, असमवायी कारण संबद्धः वर्तते, हेत्वाभासः 4विधः, न्यायमते प्रमाणानि सन्ति 4, अक्तवक्तु प्रत्ययोः संज्ञा भवति निष्ठा, अक्तवक्तु निष्ठा, यदूदे द्विवचनं प्रगृह्यम्, इचुयाशानां तालु सुप्तिगंतं पदम सुबंतं तिगंतं च पद संज्ञं स्यात्। इस प्रकार से ये प्रश्न कुछ आप लोगों के समक्ष प्रस्तुत हुए। अब देखिए, सह साकं सार्धम इति योगे कारकं भवति करणम, एकाल प्रत्ययः अपृक्तम, कादयो मावशानाः सन्ति असपर्शाः। जब आप लोग सिद्धांत कौमुदी का पारायण करते हैं तो उसमें आया है कादयो मावशानाः स्पर्शाः। भारतीय आर्य भाषायाः अवस्था सन्ति तिस्रः परः सन्निष्कर्ष संहिता, पंचानां गंगानां समाहारः समासः अस्ति अव्ययी भावः, मूर्धन्येषु अंतर्भवति श, उपयुक्तां तालिकां चिनुत, अपृक्त एकाल प्रत्ययः वृद्धिरादैच, अदेङ्गुणः इग्यणः संप्रसारणः, पुष्पेभ्यः स्पृहयति, अत्र सूत्रेण विभक्तिः वर्तते स्पृहेरीप्सितः, हर्षचरितस्य रचयिता वर्तते बाणभट्टः, वरं विरोधोऽपि समं महात्मभिः इत्यस्ति क्रादार्जुनीये, अर्थो हि कन्या परकीय एव तामद्य संप्रेष्य परिगृहीतु इति वाक्यस्य वर्तते कालिदासः। पदलालित्यं
इति सुप्रसिद्धः कविः वर्तते दण्डी। उपमा कालिदासस्य भारवे अर्थगौरवं दण्डिनः पदलालित्यं माघेशन्ति तरयो गुणाः इति कारिका वर्तते। पदलालित्याय सुप्रसिद्धः कविः दण्डिः। प्रतिमानार्थस्य प्रतिपादका शक्तिर्भवति व्यञ्जनाशक्तिर्भवति। शान्तरसस्य स्थायी भावो वर्तते समः। सौन्दरनन्द महाकाव्यस्य रचयिता वर्तते अश्वघोषः। डिम इति रूपके अङ्काः भवन्ति चत्वारः अर्थात् चतुर्थ। प्रकरणस्य उदाहरणं वर्तते भवति वृक्षकटिकं। कादम्बरी अस्ति कथा सुतेरिवार्थं स्मृतरन्वगच्छत् इत्यस्ति रघुवंशे। वाल्मीकिरामायणे प्रधानरसः वर्तते अस्ति गरुडः। हनुमानाब्धि मतरत दुष्करं हि महात्मानाम् इति वाक्यम् अलङ्कारस्य उदाहरणं वर्तते दृष्टान्तलङ्कारस्य। न्यायमते प्रमाणानि चत्वारि। शब्दो न प्रमाणमीति मतं जैनस्य। अनिर्वचनीय शब्दार्थः सदसद्भिन्नत्व। वेदान्तमते लिङ्गशरीर घटकाः षोडश। ज्ञानेन्द्रियाणां भूतांसात् उत्पत्तिः साक्तिकात्। सत्कार्यवाद साधकाः हेतवः पञ्च। शब्द विशेषगुणः आकाशस्य। संस्कारः पदार्थे अन्तर्भवति गुणे। सत्वरजस्तमसां साम्यावस्था कथ्यते मूलप्रकृतिः। अकोह विसर्जनीयानाम् उच्चारणम् स्थानं कण्ठः। वृद्धिरादैचि इति वृद्धसंख्याविधायकसूत्रम्। दंपति अस्मिन् पदे समासविग्रहः जाया च पतिश्च। अस्पर्शवर्णाः कादयोमावसानाः स्पर्शाः। परासनिष्कर्षसंहिता इति सूत्रं वर्तते। अक्तवक्तु निष्ठा धातुप्रयोगभयहेतोः विभक्ति पंचमी। पुष्पेभ्यः स्पृहयति इत्यत्र चतुर्थी विभक्ति विधायकं सूत्रं स्पृहेरिप्सितः। समीचीनां तालिकां चिनुत तुल्याशपर्तनं श्रवणम् उच्चैरुदातः सुप्तिगन्तं पदं युस्त्राख्यो नदिः। कस्तावत् अर्धस्वरम् इति निर्दिश्यतां य संध्यक्षर वर्तते ओ। हितं मनुहारि च दुर्लभं वचे। वचः अस्ति किरातार्जुनीये। उत्तररामचरिते अंगिरसः गरुडः। कस्तावत् पदस्य मुख्यार्थः वाच्यार्थः। नाटके इतिवृत्तं प्रसिद्धं। रूपकेषु प्रस्तावनास्थानेति उच्यते भासस्य। कस्मिन् सन्ति त्रयो गुणाः शिशुपालवधे। माघे सन्ति त्रयो गुणाः इत्युक्ते माघस्य कृते वर्तते शिशुपालवधं। तर्हि कस्मिन् सन्ति त्रयो गुणाः माघे सन्ति त्रयो गुणाः। उपमा कालिदासस्य भारवे अर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। भगवद्गीता महाभारतस्य दृश्यते भीष्मपर्वणि। अस्थायी भावः वर्तते अष्ट। रत्नावली काव्यप्रभेदे अन्तर्भवति। नाटिकायाम् अविधा पुक्षभूता लक्षणा भाडे नायकः भवति बिटः। शान्तरसस्य अस्थायी भावः निर्वेदः। केवल रसप्रस्थानस्य प्रवर्तकः भरतः। सन्देशकाव्यप्रस्थानं समारब्धं कालिदासेन। नाटके अर्थप्रकृतयः पञ्च। स्वप्नवासदत्ते अङ्काः सन्ति षट्। काकृते भाषरचिता नास्ति वासवदत्ता। अत्र समीचीनां तालिकां चिनुत नागानन्दं श्रीहर्षः। श्रीहर्षस्य कृते वर्तते नागानन्दं। जयदेवस्य कृते वर्तते गीतगोविन्दं। विष्णुशर्मा कृते वर्तते पञ्चतन्त्रं। बाणभट्टस्य कृते वर्तते हर्षचरितम् इति। यज्ञे यजुर्वेदसम्बद्धो अस्ति उदगाता। त्रिष्टुपछन्दस्य अक्षराणि भवन्ति। अत्र किञ्चित् त्रुटि वर्तते। अनुष्टुपछन्दं वर्तते। अनुष्टुपछन्दे छन्दसि अक्षराणि भवन्ति 32। ज्योतिर्विज्ञानम् आश्रित्य असौ वेदानां कालनिर्धारणम् अकरोत् लोकमान्यतिलकः। सत्यमस्ति दाराशिकोः उपनिषदाम् अनुवादं कृतवान्। रक्षार्थं वेदानामध्येयं व्याकरणम् इति कथनं पतञ्जलेः। कल्पसाहित्ये न परिगण्यते कात्यायनप्रणीतं वार्तिकं। सत्यमस्ति पिङ्गलछन्दशास्त्रः।
पतंजल अनुसारेण ऋग्वेदस्य शाखा वर्तते 21, शाङ्ख्यमते सूक्ष्मशरीर अवयवाः 18, अवैदिकं शास्त्रं वर्तते जैनदर्शनं, तत्त्वमसीत्यत्र लक्षणा वर्तते जहद लक्षणा वर्तते, परमाणुविशेषयोः सम्बद्धा समवायसम्बद्धः अलौकिकसन्निकर्षः केन न स्वीकृतः विश्वनाथ महाचार्येण केवलान्वित्वा अस्ति स्वभाववदवृत्तित्वं, सत्यमस्ति न्यायमते मनुष्योऽपि भूत्वमस्ति, शाङ्ख्यमते अहङ्कारः त्रिविधः, न्यायमते पदार्थयोः सम्बद्धनियामकः, योग्यता मंगलम कतिविधं भवति त्रिविधं भवति, माठरवृत्तिः शाङ्खसूत्रस्य, भारद्वाजवृत्तिः वैशेषिकसूत्रं, विश्वनाथवृत्तिः न्यायसूत्रं, भोजवृत्तिः योगसूत्रञ्च। सत्यमस्ति अतस्ततो अन्यथा भावः विवर्तः, गुणवा संज्ञा विधायक सूत्रं वर्तते अदें गुणः, अप्रयुक्त प्रत्ययः अप्रयुक्त संज्ञा वर्तते प्रत्ययस्य, नदी संज्ञा संज्ञक शब्दः नास्ति सरित, इदुदेदुवचनं प्रगृह्यं, गाम दोग्धिपयः इत्यत्र गामपदे कर्मसंज्ञा भवति, अकथितं च इत्यनेन सूत्रेण भवति। कटे आस्ते आधारो वर्तते औपश्लेषिका, द्वितीया चतुर्थौ भवतः नमः योगे, नीलोत्पलम् इत्यत्र नपुंसकं सूत्रेण भवति, परवलिंग द्वन्द्व तत्पुरुषयोः, भूतपूर्वः इत्यत्र भूतशब्दस्य पूर्वप्रयोगः केवलसमासत्वात्, पूर्वपदार्थप्रधानो व्ययभावः, अश्वपदविग्रह हरौ इति नदीभिश्च पंचगंगम, अलौकिक विग्रह प्राप्त धनसु धन उदक धनसु, केन्तुं वर्गस्य भाषा वर्तते लैटिन भाषा, संस्कृत भाषायाः घ ध भ वर्णा जर्मनी भाषायां भवन्ति, ग द ब भवन्ति, संचीर्णे देवशिखेव रात्रौ इति मुक्तं रघुवंशे कथा प्रसंगे वर्णिता अस्ति, इन्दुमती स्वयंवरे, मेघदूते यक्षणानां वसति वर्तते अलकायां, रिक्ताः सर्वो भवति हि लघु पूर्णता गौरवाय इत्युक्ति वर्तते मेघेन। किरातार्जुनीये किरात इति शब्दस्य बोधकः शङ्करस्य, रैवतकपर्वतस्य वर्णनं काव्ये वर्तते शिशुपालवधे, सत्यमस्ति दशकुमारचरिते अष्टोक्ष्वाशाः सन्ति, आर्जवं हि कुटिलेषु न नीतिः इति युक्तिं वर्तते, इति मुक्ति वर्तते ग्रन्थस्य नैषधीयचरितस्य अस्ति, तस्य अशेषत्रिभुवनसुन्दरम् अतिशयितन कुबरं रूपमाशीत पुण्डरीकस्य, रूपकेषु आमुखम् अस्थापनेति उच्यते भासस्य, अविधा पुक्षभूता भवति लक्षणा, श्रीशङ्को मते स्थायी रसो भवति अनुमितः, कालक्रमानुसृतां तालिकां चिन्तो भामः दण्डी वामनः विश्वनाथः, कालक्रमानुसृतां काल के क्रम के अनुसार तालिकाओं में कवियों को चुनिए जो ग्रंथकार हुए हैं। तो भामह जी पहले आए, 6वीं शताब्दी माना जाता है, दंडी वामन विश्वनाथ क्रम है। अभिज्ञान शाकुंतलम वर्तते नाटकम, त्रिपुरदाह वर्तते डिमः, कपर्न कंदर्प केली वर्तते भाण लीला मधुरम वर्तते प्रहसन इति। आवाहनं देवानां वहनञ्च हविषाम् इत्यस्ति अग्निकर्म, रसानुप्रदानं वित्रवधः इत्यस्ति इंद्रकर्म। काण्डवसंहिताः वर्तते यजुशुक्लयजुर्वेदस्य, संख्यया स्वर अर्हाङ्कनं भवति सामवेदे, स्वाध्यायान्नप्रमदः इति वर्तते तैत्तिरीयोपनिषदि। पुरोरवा उर्वशी संवादो वर्तते ऋग्वेदस्य दशमे मण्डलेति समीचीनं। दशममण्डले शर्मापाणि सूक्तस्य छन्दो वर्तते त्रिष्टुपछन्दः। बालगङ्गाधरतिलकानुसारं ऋग्वेदस्य कालः ख्रीस्तपूर्वं वर्तते 5,000 इत्युक्ते 5,000। माध्यन्दिनीयसंहिताम् उदात्तस्वरस्य अङ्कनं भवति किमपि न। मन्त्रब्राह्मणयोः सम्मिश्रणं वर्तते कृष्णयजुर्वेदे। शुक्लयजुर्वेद
शुक्लयजुर्वेद माध्यन्दिन संहितायां मंत्रसंख्या वर्तते 1975 इत्युक्ते 1975 शिक्षाग्रन्थेषु प्रतिपाद्यते उच्चारणधर्मः सदकार्यवादे उत्पत्तेः पूर्वं कार्यं भवति अव्यक्तरूपेण सता सांख्यदर्शने पृथिव्याः प्रादुर्भावः अस्ति गन्धमात्रात् त्रिविधं प्रमाणं विद्यते सांख्यदर्शने त्रिकालमभ्यन्तरं करणम् ईश्वरकृष्णमते अद्वैतवेदान्तो जीवब्रह्मणोः स्वरूपं जीवब्रह्मैक्यम् अध्यारोपलक्षणम् अस्ति वस्तूनि अवस्तु आरोपः इति अध्यारोपः अनुबन्धः अस्ति त्रिविधः इत्युक्ते सत्सदभ्याम् अनिर्वचनीयम् अस्ति अज्ञानं न्यायदर्शने प्रमाणानि सन्ति चत्वारि गगनारविन्दं सुरभि इत्यत्र हेत्वाभासः आश्रयसिद्धः न्यायानुसारं प्रमेयाः सन्ति 12 वेमादिकं पटस्य अस्ति निमित्तकारणम् एकालप्रत्ययः अपृक्त एकालप्रत्ययः अक्तवक्तुनिष्ठा इति उच्यते विभाषायाः लक्षणं नवेति विभाषा नदीसंज्ञायाः उल्लिखिते स्त्राख्यो नदी अदेङ्गुणः प्रदे समीचीनां तालिकां चुनुत अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् आदै च वृद्धिरादै च सुप्तिगन्तं पदम् अचोन्त्यादटी अचामध्ययो अन्तः सादृश्य तट्संज्ञः स्यात् साधकतमं करणम् अंतर्धौर्येना दर्शनम् इच्छन्ति तत्र विभक्तिः षष्ठी संख्यापूर्वः समासः द्विगुः उपकृषणम् इत्यस्य पदस्य विग्रहः वर्तते कृषणस्य समीपम् उपकृषणम् इति।